श्री आदित्यकवचम्। ओम अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदिश्छन्दसि गिणिरीति बीजम् सूर्य इति शक्तिः आदित्येति कीलकम्। श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरस्तदा वन्ध्यम् ग्रहेश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कण्ठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठौ जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ वर्धनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वम् यातयां विवर्जितम् सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्मं ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् य पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरस्तदा वन्ध्यम् ग्रहेश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कण्ठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्वो नाभिं पातु नभोमणिः
द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठौ जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ वर्धनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालकिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयां विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्मं ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं य पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या बालकिल्यादिभिर्व्रतं देवासुरस्तदा वन्ध्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कण्ठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठौ जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ वर्धनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालकिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयां विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्मं ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः
कृतकृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं य पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरस्तदा वन्ध्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कंठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठौ जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ वर्धनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयां विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्मं ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं य पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरस्तदा वन्ध्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कंठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्वो नाभिं पातु नभोमणिः
द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठौ जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ वर्धनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालकिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयां विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्मं ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं य पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या बालकिल्यादिभिर्व्रतं देवासुरस्तदा वन्ध्यं ग्रहेश्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कण्ठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठौ जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ वर्धनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालकिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयां विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्मं ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः
कृतकृत्यो भवस्तदा ऋगादि सकलान् वेदान् यातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् य पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरस्तदा वन्ध्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कण्ठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठौ जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ वर्धनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयां विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्मं ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवस्तदा ऋगादि सकलान् वेदान् यातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् य पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्व्रतम् देवासुरस्तदा वन्ध्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथ कण्ठं पातु विभावसुः स्कन्धो गृहपति पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी
उरु पातु सुरश्रेष्ठौ जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषां पतिः पादौ वर्धनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालकिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयां विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्मं ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवस्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं य पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् श्रीस्कान्दपुराणे गौरीखण्डे आदित्यकवचम् श्रीसूर्यार्पणमस्तु। ॐ श्रीसूर्यनारायणाय नमः।